அனைவருக்கும் என்னுடைய நமஸ்காரம். போன ஆடியோவில் 6வது ஸ்கந்தத்துல 8வது அத்தியாயத்தை பார்த்தோம். இந்த ஆடியோவில் 9வது அத்தியாயத்தை பார்க்கலாம். ஓம் நமோ பகவதே வாசுதேவாய. அத நவமோऽध्यायः. ஸ்ரீ சுக உவாச்ச. தஸ்யாசன் விஸ்வரூபஸ்ய சிராம்சி त्रीणि भारत सोमपीतं सुरापीतं अन्नादम् इति सुश्रुम स वै बर्हिषि देवेभ्यो भागं प्रत्यक्षमुच्चकैः अवदत्यस्य पितरो देवाः सप्रस्रयं नृप स एव हि ददौ भागम् परोक्षम् असुरान् प्रति यजमानो अवहद्भागम् मातृस्नेहवसानुगः तद्देवहेलनम् तस्य धर्मालीकम् सुरेश्वरः आलक्ष्य तरसा भीतः तच्छीर्षानि अच्छिनदृशा सोमपीतम् तु यत्तस्य सिर आसीत् कपिञ्जलः खलविङ्गः सुरापीतम् अन्नादम् यत्सतित्तिरिः ब्रह्महत्यामञ्जलिना जग्राह यदपीश्वरः संवत्सरान्ते तदगम् भूतानां स विशुद्धये भूमि अम्बुद्रुमयोषिद्भ्यः चतुर्धा व्यभजत् हरिः भूमिस्तुरीयं जग्राह कातपूरवरेण वै ईरिणं ब्रह्महत्याया रूपं भूमौ प्रदृश्यते तुर्यं चेदविरोहेण वरेण जगृहुर्द्रुमाः तेषां निर्यासरूपेण ब्रह्महत्या प्रदृश्यते शश्वत्कामवरेणाम्हः तुरीयं जगृहुस्त्रियः रजो रूपेण तास्वंहो मासि मासि प्रदृश्यते द्रव्यभूयो वरेणापः तुरीयं जगृहुर्मलं तासु बुद्बुतफेनाभ्यां दृष्टं तद्हरति क्षिपण्णे हतपुत्रस्ततस्त्वष्टा जुहावेन्द्राय शत्रवे इन्द्रशत्रो विवर्धस्व आचिरं जहि विद्विषम् अतान्वाहार्य पचनाद् उत्थितो घोरदर्शनः कृतान्त इव लोकानां युगान्तसमये यथा विश्वग्विवर्धमानं तम् इषुमात्रं दिने दिने दग्धशैलप्रतीकासं सन्ध्याभ्रानीकवर्चसं तप्तताम्रशिखाश्मश्रुं मध्याह्नार्क उग्रलोचनम् देदीप्यमाने त्रिशिके शूलारोप्य रोधसी नृत्यन्तम् उन्नदन्तम् च चालयन्तम् पदामहीम् दरिगम्भीरवक्त्रेण पिबता च नभस्थलम् लिखता जिह्वयक्षानि ग्रसता भुवनत्रयम् महता रौद्रदंष्ट्रेण जृम्भमानं मुहुर्मुहुः वित्रस्ता दुध्रुर्लोका वीक्ष्य सर्वे दिशो दश येनावृता इमे लोकाः तमसा त्वाष्ट्रमूर्तिना स वै वृत्र इति प्रोक्तः पापः परमदारुणः तं निजघ्नुरभिधृत्य सगणा विबुधर्षभाः स्वैर्दिव्यास्त्रशस्त्रौघैः सोऽग्रसत्तानि कृत्स्नसः ततस्ते विस्मिता सर्वे विषन्नाग्रस्ततेजसः प्रत्यञ्चम् आदिपुरुषम् उपतस्तुः समाहिताः देवावूचुः वाय्वम्बराग्नि अक्षितयस्त
त्रिलोका ब्रह्मादयो ये वयम् उद्विजन्तः हरामयस्मै बलिम् अन्तकोऽसौ बिभेदि यस्माद् अरणम् ततो नः अविस्मितम् तम् परिपूर्णकामम् स्वेनैव लाभेन समम् प्रशान्तम् विनोपसर्पति अपरम् हि बालिशः स्वलाङ्गुलेनातितितर्ति सिन्धुम् यस्योरुशृङ्गे जगतीम् स्वनावम् मनुर्यथा भक्त्य तथार दुर्गम् स एव नस्त्वाष्ट्रभयाद्धुरन्तात् त्राताश्रितान् वारिचरोऽपि नूनम् पुरा स्वयं भूरपि संयमाम्बसि उदीर्णवातोर्मिरवैखराले एकोरविन्दात्पतितस्ततार तस्माद्भयात्येन स नोऽस्तु पारः य एकैशो निजमाययानः ससर्जयेनानुसृजाम विश्वम् वयं न यस्यापि पुरः समीहतः पश्यामलिङ्गम् पृथगीशमानिनः यो नः सपत्नैर्भृशमर्ध्यमानान् देवर्षितिर्यङ्षु नित्य एव कृतावतारस्तनुविश्वमायया कृत्वात्मसात्पाति युगे युगे च तमेव देवं वयम् आत्मदैवतम् परं प्रदानं पुरुषं विश्वमन्यं व्रजाम सर्वे शरणं शरण्यं स्वानां स नो दास्यति सम्महात्मा श्रीशुक उवाच इति तेषां महाराज सुराणाम् उपतिष्ठताम् प्रतीच्यां दिश्य भूदाविः शङ्खचक्रगदाधरः आत्मतुल्यैः षोडशभिः विनाश्रीवत्स कौस्तुभौ पर्युपासितम् मुन्निद्र सरदम्बुरुहेक्षणम् दृष्ट्वा तम् अवनौ सर्व ईक्षणाह्लाद विक्लवाः दण्डवत्पतिता राजन् शनैरुत्थाय तुष्टुवुः देवा ऊचुः नमस्ते यज्ञवीर्याय वयसे उत ते नमः नमस्ते ह्यस्तचक्राय नमः सुपुरुहूतये यत्ते गतीनां तिश्रूणाम् ईशितु परमं पदम् नार्वाचीनो विसर्गस्य दातर्वेदितुमर्हति ओम नमस्तेस्तु भगवन्नारायण वासुदेव आदिपुरुष महापुरुष महानुभाव परम मंगल परम कल्याण परम कारुणिक केवल जगदाधार लोकैकनाथ सर्वेश्वर लक्ष्मीनाथ परमहंस परिव्राजकैः परमेण आत्मयोग समाधिना परिभावित परिस्फुट पारमहंस धर्मेण उद्घाटित तमः कपाटद्वारे चित्ते अपावृत आत्मलोके स्वयं उपलब्ध निज सुखानुभवो भवान् दुरवबोध इव तवायं विहारयोगः यत् असरणः अशरीर इदम् अनवेक्षित अस्मत्समवाय आत्मनैव अविक्रियमाणेन सगुणम् अगुणः सृजसि पासि हरसि अत तत्र भवान् किं देवदत्तवदिह गुणविसर्गपतितः पारतन्त्र्येण स्वकृत कुशला कुशलं फलम् उपाददाति आहोस्वित् आत्मा राम उपशमशीलः समञ्जस दर्शन उदात्त इति वावन विदामः न हि विरोध उभयं भगवति अपरिगणित गुणगणे ईश्वरे अनवगाह्य माहात्म्ये अर्वाचीन विकल्प वितर्क विचार प्रमाणाभास कुतर्क शास्त्र कलिलान्तः करणाश्रय दुरवग्रहवादिनां विवाद अनवसर
उपरत समस्त मायामये केवल एवात्ममायाम् अन्तर्धाय को नु अर्थः दुर्गड इव भवति स्वरूपद्वयाभावात् समविषममतीनां मतम् अनुसरसि यथा रज्जुकण्डकः सर्पादिदियाम् स एव हि पुनः सर्ववस्तुनि वस्तुस्वरूपः सर्वेश्वरः सकल जगत् कारण कारणभूतः सर्वप्रत्यगात्मत्वात् सर्वगुणाभासोपलक्षित एक एव पर्यवशेषितः अतः भावतव महिमामृत रससमुद्र विप्रुषा सकृत् अवलीढया स्वमनसि निष्यन्दमान अनवरत सुखेन विस्मारित दृष्ट श्रुत विषय सुकले सावासाः परम भागवता एकान्तिनो भगवती सर्वभूत प्रिय सुहृति सर्वात्मनि नितरां निरन्तरं निर्वृत मनसः कथमुहवा एते मधुमतन पुनः स्वार्थ कुशलाहि आत्मप्रिय सुहृदः साधवः त्वच्चरणाम्बुजानुसेवां विसृजन्ति न यत्र पुनरयं संसार पर्यावर्तः त्रिभुवन आत्मभवन त्रिविक्रम त्रिनयन त्रिलोक मनोहरानुभाव तवैव विभूतयः तिथि च धनुजाधयश्चापि तेषाम् अनुपक्रम समयोऽयमिति स्वात्ममायया सुरनर मृगमिश्रित जलचराकृतिभिः यथा पारधं दण्डं दण्डधर दधत्त एवं येनम् अपि भगवन् जहित्वाष्ट्रम् उदयति मन्यसे अस्माकं तावकानां तव नथानां तत तथामः तव चरण नलिन युगल ध्यानानुबद्ध हृदय निगडानां स्वलिंग विवरेण आत्मसात्कृतानाम् अनुकम्पानुरञ्चित विशद रुचिर शिशिर स्मितावलोकेन विकलित मधुर मुकर सामृत कलया च अन्तस्तापम् अनक अर्हसि समयितुम् अथ भगवन् तवास्माभिः अखिल जगत्वुत्पत्ति स्थितिलय निमित्तायमान दिव्य माया विनोदस्य सकल जीवनिकायानाम् अन्तर्हृदयेषु बहिरपि च ब्रह्म प्रत्यगात्मस्वरूपेण प्रधान रूपेण च यथा देशकाल देहावस्थान विशेषं तत् उपादान उपलम्भगतया अनुभवतः सर्व प्रत्यय साक्षिण आकाश शरीरस्य साक्षात् परब्रह्मणः परमात्मनः कियानिह वा अर्थ विशेषः विज्ञापनीयः स्यात् विस्फुलिङ्गादिभिः इव हिरण्यरेतसः अत एव स्वयं तत् उपकल्पय अस्माकं भगवतः परमगुरोः तव चरण सदफला सच्चायां विविध वृदिन संसार परिश्रमोपशमनिम् उपसृतानां भयं यत् कामेन उपसाधिताः अतो ईश जहित्वाष्ट्रं ग्रसन्तं भुवनत्रयं ग्रस्तानि येन नः कृष्ण तेजांसि अस्त्रायुधानि च हंसाय दक्रनिलयाय निरीक्षकाय कृष्णाय मृष्टयशसे निरुपक्रमाय सत्संग्रहाय भवपान्त निजाश्रमाप्तौ अन्ते परीष्टगतये हरये नमस्ते श्रीसुक उवाच अतैवम् ईटितो राजन् सादरं त्रिदशैर्हरिः स्वम् उपस्थानमाकर्ण्य प्राहतान् अभिनन्दितः श्रीभगवानुवाच प्रीतोऽहं वत्सुरश्रेष्ठा मधुपस्थान विद्यया आत्मैश्वर्य स्मृति पुंसां भक्तिश्चैव यया मयि किं दुरापं मयि प्रीते तथापि विबुधर्षभाः मय्येकान्तमतिर्नान्यते मत्तो वाञ्छति तत्त्ववित्
न वेद कृपणश्रेय आत्मनो गुणवस्तु दृक् तस्य तानिच्छतो यच्चेद् यदि सोऽपि तथाविदः स्वयं निःश्रेयसं विद्वान् न वक्त्यज्ञाय कर्म हि नराधिरोगिणोपत्यम् वाञ्छतो हि विषक्तमः मघवन् यात भद्रं वः दध्यन्यं ऋषिसत्तमं विद्याव्रत तपःसारं गात्रं याचतमाचिरम् स वा अधिगतो दध्यङ् अश्विभ्यां ब्रह्म निष्कलं यद्वा अश्वशिरो नाम तयोरमरतां व्यधात् दध्यङ् आतर्वणस्त्वष्ट्रे वर्मा वेद्यं मधत्मकं विश्वरूपाय यत्प्रादाते त्वष्टा यत्त्वं मदास्ततः युष्मभ्यं याचितोऽस्विभ्यां धर्मज्ञोऽङ्गानि दास्यति ततस्तैरायुधश्रेष्ठः विश्वकर्म विनिर्मितः येन वृत्रशिरो हर्ता मत्तेज उपबृंहितः तस्मिन् विनिहते यूयं तेजोस्त्रायुध संपदः भूय प्राप्स्यत भद्रं वः न हिंसन्ति च मत्परान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नवमोऽध्यायः। श्रीहरये नमः। श्रीहरे नमः। श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।